नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नम उद्गुरमाणाय च विघ्नते च नमाखिलते च प्रखिलते च नम इषुकृभ्यो धनुष्कृभ्यश्च वो नमः नमो वह्किरिकेभ्यो देवानाग्निहृदायेभ्यो नमो विचिन्वत्तेभ्यो नमो विक्षिणत्तेभ्यो नमः निर्हतेभ्यः द्रावे अन्धासस्पते दरिद्रनीलालोहिता यासां प्रजानामेषां पाशूनां माभेर्मोरोङ्मो च यतनायाय मृळा मेढुष्टमशिवातमशिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचारपिनाकं बिभ्रदागाहि विकीर्द्रविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रज्ञहेतयोऽन्यमस्मन्निवापन्तु ताः ख्याता सहस्राणि ये रुद्रा अधिभूम्याम् तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि अस्मिन्माहत्यर्णावेऽन्तरिक्षे भवाधि तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाश्चिदिकण्ठादिपज्ञरुद्रा उपश्रिताः तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि नीलग्रीवाश्चिदिकण्ठाः सर्वा अधक्षामाचराः तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि विश्वेषु षष्पिञ्जारा नीलग्रीवा विलोहिताः तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि नामधीपतयो विशिखासः कपर्दिनाः तेषाज्ञसहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिव्येषां वर्षमिषावः तेभ्यो दश प्राचीर्दशा दक्षिणा दश प्रतीचीर्दशोर्ध्वाः तेभ्यो नमोऽस्तु तेनो म्लयन्तु तेनो वन्तु ते यन्विष्मो यश्च नो द्वेष्टितमे साञ्जम्भे दद्मः सुरुद्रेभ्यो ये अन्तरिक्षे येषां वात इषावः तेभ्यो दश प्राचीर्दशा दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वा तेभ्यो नमोऽस्तु तेनो म्लयन्तु तेनो वन्तु ते यन्विष्मो यश्च नो द्वेष्टितमस्य योनिर्घृते श्रितो घृतं वस्य धाम स्वधमावाहमादयस्व स्वाहा घृतं वृषभवक्षि हव्यं समुद्रादूर्मिर्मधुमा उदारदुपाज्ञसुनासमामृतत्वमानुटे पितस्य नाम गुह्यं यदस्ति जिह्वा देवानाममृतस्य नाभिः निन्नाम प्रब्रावामा घृतस्यास्मिन् यज्ञे धारयामा नमोभिः उपब्रह्माशेन वत्सस्य मानं चतुश्शृङ्गो वमीत् इन्द्र एकज्ञसूर्य एकञ्जजानवेनादेकग्रस्वधया निष्ठा दक्षुः आकशीमि हिरण्ययो वेतसो मध्यासा सम्यक् सिन्धोरिव प्रार्थनेषु घनासो वातप्रमेयः पतयन्ति यह्वा वितस्य धारा शाणो हरेयति जातवेदाः कन्या इव वहतु मे तवाहु अञ्जञ्जाना अभिचाकसि ते यत्र यज्ञो घृतस्य धारा अभितत्पावन्ते अभ्यर्षतसुष्टुतिं गव्या माजिमस्मासु भद्राद्रवीणानि हत्ता यज्ञन्नायतदेवतानो घृतस्य धारा मधुमत्तवन्ते नामन्ते विश्वम्भुवानवधिश्रितमन्तः सामुद्रे यन्तरायुषा मे व्यानश्च मे सूच मे चित्तञ्च मे सुकृतञ्च मे यज्ञेन कल्पन्ताम् वित्तञ्च मे विद्यञ्च मे भूतञ्च मे भविष्यच्च मे सुगञ्च मे सुपथ्यञ्च मरुद्धञ्च मरुद्धिश्च मे
क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सुमतिश्च मे यज्ञेन कल्पन्ताम् च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वं च मे महश्च मे संविच्च मे ज्ञातं च मे क्षीरं च मे लयश्च मे सूश्च मे प्रसूश्च मे यज्ञेन कल्पन्ताम् च मे मयश्च मे प्रियञ्च मे नुकामश्च मे कामश्च मे सौमनसश्च मे भगश्च मे द्रवीणञ्च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे यशश्च मे यज्ञेन कल्पन्ताम् च मे